ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वाम् पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः एत्वक्षरमनिर्देश्य मव्यक्तम् पर्युपासते सर्वत्र गमचिन्त्यम् च कूटस्थमचलम् ध्रुवम् सन्नियमेन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधीकतरस्तेषामव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भीरवाप्यते ये सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन माम् ध्यायन्त उपासते तेषामहम् समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्थ मय्यावेशित चेतसाम् मय्येव मनाधत्स्व मयि बुद्धिम् निवेशय निवसिष्यसि मय्येव अत उरुध्वं न संशयः अथ चित्तं समाधातुं न शकनोषि मै स्थिरं अभ्यास योगेन ततो मामिच्छाप्तुम धनंजय अभ्यासेप्त समर्थोसि मदकर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिं मवाप्स्यसि कर्तुम् मध्योगमः श्रितः सर्व कर्म फल त्यागं तद्कुरु यतात्मवान् श्रीयो हिद्यानं अभ्यासाः ज्ञानात्मज्ञानं फल त्यागस् त्यागाच्छांति रनं तरम् अद्वैष्टा सर्वभूतानां निर्ममो निरहं खसुख क्षमी संतुष्ट सतत योगी यतात्मा दृढ़ निश्चय मय्यर्तमनो बुद्धिभक्त स मे द्विजते लोको लोकान्नोजते चाह हर्षामर्ष भोगैर् मुक्त ये प्रिय अनपेक्ष शुचिर्दक्ष उदासीनो गतव्यथ सर्वरंभ परित्यागी यो मद्भक्त प्रियः यो न भृश्यते न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्य प्रियः प्रिय च मित्रे च तथा मानापमानयोः शीतोष्ण सुख समःसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् मे प्रियो नरः ये तु धर्म्यामृतमिदम् यथोक्तम् पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतिव मे प्रियाः हरिः ओम् तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णारपणमस्तु श्रीगुरुचरणारविन्दारपणमस्तु पुण्डलिकावरदाहरिविठल श्री ज्ञानदेव तुकार पंडरीनाथ भगवान की जय माउली ज्ञानेश्वर महाराज की जय गुरु तुकार महाराज की जय सद्गुजोग महाराज की जय सब संतन की जय